इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः गणेश हेगडे। अथ वार्ताः। प्रधानमन्त्री श्री नरेन्द्र मोदी उक्तवान् यत् ऑपरेशन सिन्दूर अभियानेन विश्वाय प्रदर्शितं यत् यदि भारतस्य सार्वभौमत्वस्य उपरि आक्रमणं भवति तर्हि भारतस्य प्रतिक्रिया कथं भविष्यति। श्रीमोदी अवदत् यत् सैन्य कार्याचरणेन देशे सर्वत्र नूतन विश्वासस्य भावः उत्पन्नः। सः तमिलनाडुराज्यस्य गंगैकोण्डचोळपुरे प्रतिष्ठित चोळराजस्य राजेन्द्र चोळ प्रथमस्य जन्मदिवसस्य उत्सवे वदति स्म। आज का भारत अपनी सुरक्षा को सर्वोपरि रखता है। अभी ऑपरेशन सिंदूर के दौरान दुनिया ने देखा है कि कोई अगर भारत की सुरक्षा और संप्रभुता पर हमला करता है तो भारत उसे कैसे जवाब देता है। प्रधानमन्त्री श्री नरेन्द्र मोदी एक भारतं श्रेष्ठ भारतम् इत्यस्य प्रतीकरूपेण राजराजचोळस्य राजेन्द्र चोळस्य च योगदानानि विस्तारेण वदन् सांस्कृतिक शिल्पकला क्षेत्रेषु चोळसाम्राज्यस्य योगदानानां संस्तुतिं कृतवान्। श्रीमोदी अवदत् राजराजचोळस्य राजेन्द्रचोळस्य च नाम भारतस्य परिचयस्य गौरवस्य च पर्यायः वर्तते। राजराजा चोला, राजेन्द्र चोला ये नाम भारत की पहचान और गौरव के पर्याय है। चोला साम्राज्य का इतिहास और विरासत ये भारत के वास्तविक सामर्थ्य का ट्रू पोटेंशियल का उद्घोष है। प्रधानमन्त्रिणा उक्तं यत् चोळकाले प्राप्ताः आर्थिकाः सामरिकाः उन्नतयः आधुनिक भारतस्य प्रेरणास्रोताः एव सन्ति। सः अवलोकितवान् यत् भारतेन चोळसाम्राज्यस्य समये वाणिज्यिक उन्नतिं समुद्रीय मार्गाणाम् उपयोगेन कला संस्कृतेः प्रचारेण च सर्वदिशि द्रुतगत्या प्रगतिः साधिता यत् नूतन भारतस्य निर्माणार्थं प्राचीन मार्गचित्ररूपेण कार्यं करोति। श्रीमोदी प्रकाशितवान् यत् महान् राजेन्द्र चोळः गंगैकोण्ड चोळपुरं मन्दिरस्य निर्माणं कारितवान् यत् वैश्विकरूपेण वास्तुकला विस्मयरूपेण अद्यापि मान्यतां प्राप्नोति। प्रधानमन्त्रिणा इदमपि घोषितं यत् भारतीय इतिहास संस्कृतौ तयोः योगदानस्य सम्मानार्थं तमिलनाडुराज्ये चोळ सम्राट् राजराजचोळ राजेन्द्रचोळ प्रथमयोः भव्यप्रतिमाः अपि स्थापिताः भविष्यन्ति। प्रधानमन्त्री नरेन्द्र मोदी अद्य गौरवं प्रकटितवान् यत् 21 शतकस्य भारते विज्ञानं नवीनशक्त्या प्रगतिशीलं वर्तते। आकाशवाण्यां स्वस्य मन की बात इत्यस्मिन् कार्यक्रमे ह्यः राष्ट्रं सम्बोधयन् श्रीमोदी भारतीय वायुसेना दलस्य दलनायकस्य शुभांशु शुक्लस्य अन्तरिक्षात् प्रत्यागमनस्य विषये उक्तवान्। सः अवदत् यत् अधुना बालाः विज्ञानस्य अन्तरिक्षस्य च विषये जिज्ञासां प्रकटयन्ति अथ च अन्तरिक्ष वैज्ञानिकाः भवितुं महत्वाकांक्षां विकासयन्तः सन्ति। अस्य मासस्य प्रारम्भे दुबई नगरे आयोजिते अन्ताराष्ट्रिय रसायनशास्त्रस्य ओलम्पियाड् क्रीडायां 3 स्वर्णपदकानि 2 रजतपदके 1 कांस्यपदकं च प्राप्य राष्ट्राय गौरवं प्रदातॄणां भारतीय छात्राणां प्रशंसाम् अकरोत्। प्रधानमन्त्रिणा उक्तं यत् भारतेन गणितजगति स्वस्थानं सुदृढं कृतम्। प्रधानमन्त्री सबलम् उक्तवान् यत् अग्रिममासे मुम्बईनगरे खगोलशास्त्रस्य अथ भौतिकशास्त्रस्य ओलम्पियाड् इति रसप्रश्न प्रतियोगिताः भविष्यन्ति यत्र हि प्रायः 60 देशाः भागं गृह्णन्ति। अद्य लोकसभायाम् ऑपरेशन सिन्दूर विषये चर्चा आरभ्यते इत्यपेक्षा वर्तते। संसदीय कार्याणां मन्त्री किरेण रिजिजुः सूचितवान् आसीत् यत् पहलगाम नगरे आक्रमणस्य विषये सिन्दूर कार्यक्रमस्य अन्तर्गतं भारतस्य प्रतिक्रियायाः विषये च विशेषचर्चा प्रचलति मानसून संसदसत्रे भविष्यति। श्री रिजिजुः इत्यमुना उक्तं यत् लोकसभा सभापतिः ओम बिर्ला इत्यस्य अध्यक्षतायां व्यापार परामर्श समित्याः संगोष्ठ्याम् एतस्य निर्णयः कृतः। जॉर्जिया देशस्य बटुमी इत्यत्र प्रचाल्यमानायां FIDE महिला चतुरंग विश्वचषक क्रीडायां भारतीय क्रीडिके ग्रैंडमास्टर कोनेरु हम्पी तथा दिव्या देशमुखः च विजेतृ निर्णयार्थं द्रुततर क्रीडायां स्पर्धिष्यतः इति वार्ताः।